stage for the dance performance of Bharatanatyam. Please come. सकं विनाशि लोकरक्षकं मुदाकरातमोदकं सदा मुक्तिसाधकं कलाधरावतं सकं विनाशि लोकरक्षकम् अनायकैकनायकं विनाशिते भगैत्यकं तदा शुभाशुनाशकं नमामि तं विनायकम् अनायकैकनायकं विनाशिते भगैत्यकं तदा शुभाशुनाशकं नमामि तं विनायकम् नमामि तं विनायकम् भीकरं नमोदिताकमास्वरं नमत्सुरारिमुज्जलं नताधिकापदुद्धरं नदेतरातिभीकरं नमोदिताकमास्वरं नमत्सुरारिमुज्जलं नताधिकापदुद्धरं सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम् सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम् परात्परं निरन्तरम् महागणेशपञ्चरत्नमादरेण योन्महं प्रजपतिप्रभातके हृदि स्मरं गणेश्वरं महागणेशपञ्चरत्नमादरेण योन्महं प्रजपतिप्रभातके हृदि स्मरं गणेश्वरं मनोगतामदोषतां सुसाहितीं सुपुत्रतां समाहितायुरष्टभूतिमप्युप्रीतिसोचिराम् मनोगतामदोषतां सुसाहितीं सुपुत्रतां समाहितायुरष्टभूतिमप्युपैतिसोचिराम् अभ्युपैतिसोचिराम् Like to give a small token of love with the Clarks Exotica to a small gift to the Shrestha. So I call upon Varun sir to come on. Our General Manager Varun Sharma should come.